శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. మణిద్వీప వర్ణన దేవీ భాగవతంలోనిది. అథ శ్రీమద్దేవీ భాగవతే ద్వాదశ స్కందే దశమోऽధ్యాయః. వ్యాస ఉవాచ బ్రహ్మలోకాదూర్ధ్వభాగే సర్వలోకోऽస్తి యశ్రుతః మణిద్వీపః స ఏవాస్తి యత్ర దేవీ విరాజితే. सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः पुरा पराम्बयैवायं कल्पितो मनसेच्छया. सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकस्मृतः न तत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित्. छत्रीभूतं त्रिजगतो भवसन्तापनाशकं छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तमा. बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः. मरुत्सङ्घट्टनोत्कीर्णतरङ्गशतसङ्कुलः रत्नाच्छवालुकायुक्तो जुषशङ्खसमाकुलः वीचिसङ्घर्षसञ्जातलहरीकणशीतलः नानाध्वजसमायुक्ता नानापोतगतागतैः विराजमानः परितस्तीररत्नद्रुमो महान्. तदुत्तरमयो धातुनिर्मितो गगने ततः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान्. नानाशस्त्रप्रहरणा नानायुद्धविशारदा रक्षकानि वसन्त्यत्र मोदमानाः समं ततः. चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप. दर्शनार्थं समायान्ति ये देवा जगदीशितुः तेषां गणावसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयहेशाखुराघातबधिरीकृतदिङ्मुखः गणैः किल किलारावैर्वेत्रहस्तैश्च ताडिता. सेवका देवसङ्घानां भ्राजन्ते तत्र भूमिप. तस्मिन् कोलाहले राजन्नः शब्दः केनचित् क्वचित् कस्यचित् श्रूयतेऽत्यन्तं नानाध्वनिसमाकुले. पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिता. तदुत्तरं महासारधातुर्निर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्छिरः तेजसा स्याच्छतगुणः पूर्वसालादयं परः. गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च. निरन्तरं पुष्पयुता सदा फलसमन्विता नवपल्लवसंयुक्ता परसौरभसङ्कुला पनसावकुलालोध्राः कर्णिकाराश्च सिंसपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फलास्तदा पाटला मुचुकुन्दाश्च फलिन्यो जघने फला तालास्तमालाः सालाश्च कङ्कोला नागभद्रका पुन्नागाः पीलवः साल्वका वै कर्पूरशाखिनः
अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमा गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डका चाम्पेयबन्धुजीवाश्च तथा वै कनकद्रुमा काला गुरुद्रुमाश्चैव तथा चन्दनपादपा खर्चूरायुधिकास्तालपर्ण्यश्चैव तथेक्षवः क्षीरवृक्षाश्च खदिराश्चिन्ताभल्लातकास्तदा रुचकाः कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीसतैर्युक्तान्येवं सन्ति धराधिप कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिता निर्यासस्राविणः सर्वे स्निग्धछायास्तरोत्तमा नानाऋतुभवा वृक्ष नानापक्षिसमाकुला नानाऋतुभवा वृक्षा नानापक्षिसमाकुला नानारसस्राविणीभिर्नदीभिरतिशोभिता पारावतशुकप्राता सारिका पक्षमारुतै हंसपक्षसमुद्भूतवातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवनपूरितं तद्वनोत्तमम् सहितं हरिणीयूथैर्दावमानैरितस्ततः नृत्यर्पह्रिकदम्बस्य केकारा वै सुखप्रदै नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्रसमाकारा उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरुणां पुष्पाणि काञ्चनाभानि भूमिपा पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्तेनर्तुनासिनं पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभाषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतः स्मेरवदने सुमस्तबककन्दुकै अतीव रम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनम् ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समृच्छाय स्मृतोऽप्यस्य सप्तयोजनसंख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयो नृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्फलानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्य वाटिकायां नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिता नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः
पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारः शोभितो राजन् शीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयः शुभः प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयोः स्मृता सालयोरधिराधस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचः स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रसो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीश्च नभस्य श्री स्वरस्यारस्य मालिनी अम्बादुलानितर्निश्च भ्रमन्ती मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मता वर्षर्तोर्त्वादशप्रोक्ता शक्तयो मदविह्वला नवपल्लववृक्षाश्च नवीनलतिकान्विता हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवाः सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थं समर्पिता ते गणानि वसन्त्यत्र सविलासाश्च साङ्गना आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरदृतुरनामयः इषुलक्ष्मीरुर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गना सपरिच्छदा पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालक पारिजाताटवीमध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणात् सर्वान् ये देवी कर्मकारिणः तत्रादिनादः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृप सहस्रीश्च सहस्रश्रीत्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालः सम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधारा प्रवर्तन्ते सहस्रशः याभिर्निपीतपीताभिर्निजानन्दोऽनुभूयते तत्रादिनादः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपस्रीश्च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्नमहानन्दसमन्विता साङ्गना परिवारैस्तु सङ्घसः परिवारिता स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः
पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृता प्राकारो यस्य रत्नस्य तद्रत्नरचिताद्रुमा वनभूपक्षिणश्चैव रत्नवर्णजलानि च मण्डपामण्डपस्तम्भाः सरांसि कमलानि च प्राकारे तत्र यद्यत् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृप दिक्पालानि वसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मरूपा स्फूर्जत्वरायुधा पूर्वाशायां समुत्तुङ्गशृङ्गापुरमरावती नानोपवनसंयुक्तो महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेनापरिवृतो राजतेऽत्र शतक्रतुः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरी वह्निपूसदृशी नृप स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां याशायं यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निर्वृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाजुषसमारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुल वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिपा यक्षाधिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलो धननायकः मणिभद्रः पूर्णभद्रो मणिमान् मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतम् मन्युमान्दीप्तनयनो बद्धपृष्ठमहेशुदिः स्फूर्जद्धनुर्वामहस्तोऽधिज्य धन्वभिरावृतः स्वसमानैरसङ्ख्यातरुद्रैः शूलवरायुधैः विकृतास्यैकराळास्वैर्वमद्वह्निभिरास्यतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचरा ये च भूमिचरा स्मृता रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः रुद्राणि कोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्टडामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते
मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदाधिगणावृतः निनदट्टमरुध्वानैर्बधिरीकृतदिङ्मुखः अट्टहासास्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्घसमाविष्टो भूतावासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च इति श्रीमद्देवी भागवते महापुराणे द्वादशस्कन्धे मणिद्वीपवर्णनं नाम 10मोऽध्यायः।